अथ श्री शनि पंचक स्तोत्रम्। सर्वाधिदुःखहरणं ह्यपराजितं तं मुख्यामरेन्द्रमहितं वरं द्वितीयम् अक्षोभ्यमुत्तमशूरं वरदानमार्किं वन्दे शनैश्चरमहं नवखेटशस्तम् आकर्णपूर्णधनुषं ग्रहमुख्यपुत्रं सन्मर्त्यमोक्षफलदं शुकुलोद्भवं तम् आत्मप्रियङ्करं पारचिरप्रकाशं वन्दे शनैश्चरमहं नवखेटशस्तम् अक्षय्यपुण्यफलदं करुणाकटाक्षं चायुष्करं शूरवरं तिलभक्ष्यहृद्यं दुष्टाटवीहुतभुजं ग्रहमप्रमेयं वन्दे शनैश्चरमहं नवखेटशस्तम् ऋग्रूपिणं भवभयापहघोररूपं चोचस्थसत्फलकरं घटनक्रनाथम् आपन्निवारकं सत्यरिपुंबलाढ्यं वन्दे शनैश्चरमहं नवखेटशस्तम् एनौघनाशनं सदा मनार्तिकरं पवित्रं नीलाम्बरं सुनयनं करुणानिधिं तम् ऐश्वर्यकार्यकरणं च विशालचित्तं वन्दे शनैश्चरमहं नवखेटशस्तम् सर्वाधिदुःखहरणं ह्यपराजितं तं मुख्यामरेन्द्रमहितं वरं द्वितीयम् अक्षोभ्यमुत्तमशूरं वरदानमार्किं वन्दे शनैश्चरमहं नवखेटशस्तम् आकर्णपूर्णधनुषं ग्रहमुख्यपुत्रं सन्मर्त्यमोक्षफलदं शुकुलोद्भवं तम् आत्मप्रियङ्करं पारचिरप्रकाशं वन्दे शनैश्चरमहं नवखेटशस्तम् अक्षय्यपुण्यफलदं करुणाकटाक्षं चायुष्करं शूरवरं तिलभक्ष्यहृद्यं दुष्टाटवीहुतभुजं ग्रहमप्रमेयं वन्दे शनैश्चरमहं नवखेटशस्तम् ऋग्रूपिणं भवभयापहघोररूपं चोचस्थसत्फलकरं घटनक्रनाथम् आपन्निवारकं सत्यरिपुंबलाढ्यं वन्दे शनैश्चरमहं नवखेटशस्तम् एनौघनाशनं सदा मनार्तिकरं पवित्रं नीलाम्बरं सुनयनं करुणानिधिं तम् ऐश्वर्यकार्यकरणं च विशालचित्तं वन्दे शनैश्चरमहं नवखेटशस्तम् सर्वाधिदुःखहरणं ह्यपराजितं तं मुख्यामरेन्द्रमहितं वरं द्वितीयम् अक्षोभ्यमुत्तमशूरं वरदानमार्किं वन्दे शनैश्चरमहं नवखेटशस्तम् आकर्णपूर्णधनुषं ग्रहमुख्यपुत्रं सन्मर्त्यमोक्षफलदं शुकुलोद्भवं तम् आत्मप्रियङ्करं पारचिरप्रकाशं वन्दे शनैश्चरमहं नवखेटशस्तम् अक्षय्यपुण्यफलदं करुणाकटाक्षं चायुष्करं शूरवरं तिलभक्ष्यहृद्यं दुष्टाटवीहुतभुजं ग्रहमप्रमेयं वन्दे शनैश्चरमहं नवखेटशस्तम् ऋग्रूपिणं भवभयापहघोररूपं चोचस्थसत्फलकरं घटनक्रनाथम् आपन्निवारकं सत्यरिपुंबलाढ्यं
वन्दे शनैश्चरमहं नवखेटशस्तम् येनौघनासन सदा मनार्तिकरं पवित्रम् नीलाम्बरं सुनयनं करुणानिधिं तम् ऐश्वर्यकार्यकरणं च विशालचित्तम् वन्दे शनैश्चरमहं नवखेटशस्तम् सर्वाधिदुःखहरणं ह्यपराजितं तं मुख्यामरेन्द्रमहितं वरं द्वितीयम् अक्षोभ्यमुत्तमशुरं वरदानमार्किं वन्दे शनैश्चरमहं नवखेटशस्तम् आकर्णपूर्णधनुषं ग्रहमुख्यपुत्रं सन्मर्त्यमोक्षफलदं शुकुलोद्भवं तम् आत्मप्रियङ्करं पारचिरप्रकाशं वन्दे शनैश्चरमहं नवखेटशस्तम् अक्षय्यपुण्यफलदं करुणाकटाक्षं चायुष्करं सुरवरं तिलभक्ष्यहृद्यं दुष्टाटवीहुतभुजं ग्रहमप्रमेयं वन्दे शनैश्चरमहं नवखेटशस्तम् ऋग्रूपिणं भवभयापहघोररूपं चोचस्थसत्फलकरं घटनक्रनाथम् आपन्निवारकं सत्यरिपुं वन्दे शनैश्चरमहं नवखेटशस्तम् येनौघनासन सदा मनार्तिकरं पवित्रम् नीलाम्बरं सुनयनं करुणानिधिं तम् ऐश्वर्यकार्यकरणं च विशालचित्तम् वन्दे शनैश्चरमहं नवखेटशस्तम् सर्वाधिदुःखहरणं ह्यपराजितं तं मुख्यामरेन्द्रमहितं वरं द्वितीयम् अक्षोभ्यमुत्तमशुरं वरदानमार्किं वन्दे शनैश्चरमहं नवखेटशस्तम् आकर्णपूर्णधनुषं ग्रहमुख्यपुत्रं सन्मर्त्यमोक्षफलदं शुकुलोद्भवं तम् आत्मप्रियङ्करं पारचिरप्रकाशं वन्दे शनैश्चरमहं नवखेटशस्तम् अक्षय्यपुण्यफलदं करुणाकटाक्षं चायुष्करं सुरवरं तिलभक्ष्यहृद्यं दुष्टाटवीहुतभुजं ग्रहमप्रमेयं वन्दे शनैश्चरमहं नवखेटशस्तम् ऋग्रूपिणं भवभयापहघोररूपं चोचस्थसत्फलकरं घटनक्रनाथम् आपन्निवारकं सत्यरिपुं वन्दे शनैश्चरमहं नवखेटशस्तम् येनौघनासन सदा मनार्तिकरं पवित्रम् नीलाम्बरं सुनयनं करुणानिधिं तम् ऐश्वर्यकार्यकरणं च विशालचित्तम् वन्दे शनैश्चरमहं नवखेटशस्तम् सर्वाधिदुःखहरणं ह्यपराजितं तं मुख्यामरेन्द्रमहितं वरं द्वितीयम् अक्षोभ्यमुत्तमशुरं वरदानमार्किं वन्दे शनैश्चरमहं नवखेटशस्तम् आकर्णपूर्णधनुषं ग्रहमुख्यपुत्रं सन्मर्त्यमोक्षफलदं शुकुलोद्भवं तम् आत्मप्रियङ्करं पारचिरप्रकाशं वन्दे शनैश्चरमहं नवखेटशस्तम् अक्षय्यपुण्यफलदं करुणाकटाक्षं चायुष्करं सुरवरं तिलभक्ष्यहृद्यं
दुष्टाटवीहुतभुजं ग्रहमप्रमेयं वन्दे शनैश्चरमहं नवखेटशस्तं ऋग्रूपिणं भवभयापहघोररूपं चोचस्थसत्फलकरं घटनक्रनाथम् आपन्निवारकं सत्यरिपुं बलाढ्यं वन्दे शनैश्चरमहं नवखेटशस्तं येनौघनाशनं सदा मनार्तिकरं पवित्रं नीलाम्बरं सुनयनं करुणानिधिं तम् ऐश्वर्यकार्यकरणं च विशालचित्तं वन्दे शनैश्चरमहं नवखेटशस्तं सर्वाधिदुःखहरणं ह्यपराजितं तं मुख्यामरेन्द्रमहितं वरं द्वितीयम् अक्षोभ्यमुत्तमशूरं वरदानमार्किं वन्दे शनैश्चरमहं नवखेटशस्तं आकर्णपूर्णधनुषं ग्रहमुख्यपुत्रं सन्मर्त्यमोक्षफलदं शुकुलोद्भवं तम् आत्मप्रियङ्करं पारचिरप्रकाशं वन्दे शनैश्चरमहं नवखेटशस्तं अक्षय्यपुण्यफलदं करुणाकटाक्षं चायुष्करं शूरवरं तिलभक्ष्यहृद्यं दुष्टाटवीहुतभुजं ग्रहमप्रमेयं वन्दे शनैश्चरमहं नवखेटशस्तं ऋग्रूपिणं भवभयापहघोररूपं चोचस्थसत्फलकरं घटनक्रनाथम् आपन्निवारकं सत्यरिपुं बलाढ्यं वन्दे शनैश्चरमहं नवखेटशस्तं येनौघनाशनं सदा मनार्तिकरं पवित्रं नीलाम्बरं सुनयनं करुणानिधिं तम् ऐश्वर्यकार्यकरणं च विशालचित्तं वन्दे शनैश्चरमहं नवखेटशस्तं सर्वाधिदुःखहरणं ह्यपराजितं तं मुख्यामरेन्द्रमहितं वरं द्वितीयम् अक्षोभ्यमुत्तमशूरं वरदानमार्किं वन्दे शनैश्चरमहं नवखेटशस्तं आकर्णपूर्णधनुषं ग्रहमुख्यपुत्रं सन्मर्त्यमोक्षफलदं शुकुलोद्भवं तम् आत्मप्रियङ्करं पारचिरप्रकाशं वन्दे शनैश्चरमहं नवखेटशस्तं अक्षय्यपुण्यफलदं करुणाकटाक्षं चायुष्करं शूरवरं तिलभक्ष्यहृद्यं दुष्टाटवीहुतभुजं ग्रहमप्रमेयं वन्दे शनैश्चरमहं नवखेटशस्तं ऋग्रूपिणं भवभयापहघोररूपं चोचस्थसत्फलकरं घटनक्रनाथम् आपन्निवारकं सत्यरिपुं बलाढ्यं वन्दे शनैश्चरमहं नवखेटशस्तं येनौघनाशनं सदा मनार्तिकरं पवित्रं नीलाम्बरं सुनयनं करुणानिधिं तम् ऐश्वर्यकार्यकरणं च विशालचित्तं वन्दे शनैश्चरमहं नवखेटशस्तं सर्वाधिदुःखहरणं ह्यपराजितं तं मुख्यामरेन्द्रमहितं वरं द्वितीयम् अक्षोभ्यमुत्तमशूरं वरदानमार्किं वन्दे शनैश्चरमहं नवखेटशस्तं आकर्णपूर्णधनुषं ग्रहमुख्यपुत्रं
सन्मर्त्यमोक्षफलदं शुकुलोद्भवं तम् आत्मप्रियङ्करं पारचिरप्रकाशं वन्दे शनैश्चरमहं नवखेटशस्तम् अक्षय्यपुण्यफलदं करुणाकटाक्षं चायुष्करं शूरवरं तिलभक्ष्यहृद्यं दुष्टाटवीहुतभुजं ग्रहमप्रमेयं वन्दे शनैश्चरमहं नवखेटशस्तम् ऋग्रूपिणं भवभयापहघोररूपं चोचस्थसत्फलकरं घटनक्रनाथम् आपन्निवारकं सत्यरिपुंबलाढ्यं वन्दे शनैश्चरमहं नवखेटशस्तम् एनौघनाशनं सदा मनार्तिकरं पवित्रं नीलाम्बरं सुनयनं करुणानिधिं तम् ऐश्वर्यकार्यकरणं च विशालचित्तं वन्दे शनैश्चरमहं नवखेटशस्तम् सर्वाधिदुःखहरणं ह्यपराजितं तं मुख्यामरेन्द्रमहितं वरं द्वितीयम् अक्षोभ्यमुत्तमशूरं वरदानमार्किं वन्दे शनैश्चरमहं नवखेटशस्तम् आकर्णपूर्णधनुषं ग्रहमुख्यपुत्रं सन्मर्त्यमोक्षफलदं शुकुलोद्भवं तम् आत्मप्रियङ्करं पारचिरप्रकाशं वन्दे शनैश्चरमहं नवखेटशस्तम् अक्षय्यपुण्यफलदं करुणाकटाक्षं चायुष्करं शूरवरं तिलभक्ष्यहृद्यं दुष्टाटवीहुतभुजं ग्रहमप्रमेयं वन्दे शनैश्चरमहं नवखेटशस्तम् ऋग्रूपिणं भवभयापहघोररूपं चोचस्थसत्फलकरं घटनक्रनाथम् आपन्निवारकं सत्यरिपुंबलाढ्यं वन्दे शनैश्चरमहं नवखेटशस्तम् एनौघनाशनं सदा मनार्तिकरं पवित्रं नीलाम्बरं सुनयनं करुणानिधिं तम् ऐश्वर्यकार्यकरणं च विशालचित्तं वन्दे शनैश्चरमहं नवखेटशस्तम् सर्वाधिदुःखहरणं ह्यपराजितं तं मुख्यामरेन्द्रमहितं वरं द्वितीयम् अक्षोभ्यमुत्तमशूरं वरदानमार्किं वन्दे शनैश्चरमहं नवखेटशस्तम् आकर्णपूर्णधनुषं ग्रहमुख्यपुत्रं सन्मर्त्यमोक्षफलदं शुकुलोद्भवं तम् आत्मप्रियङ्करं पारचिरप्रकाशं वन्दे शनैश्चरमहं नवखेटशस्तम् अक्षय्यपुण्यफलदं करुणाकटाक्षं चायुष्करं शूरवरं तिलभक्ष्यहृद्यं दुष्टाटवीहुतभुजं ग्रहमप्रमेयं वन्दे शनैश्चरमहं नवखेटशस्तम् ऋग्रूपिणं भवभयापहघोररूपं चोचस्थसत्फलकरं घटनक्रनाथम् आपन्निवारकं सत्यरिपुंबलाढ्यं वन्दे शनैश्चरमहं नवखेटशस्तम् एनौघनाशनं सदा मनार्तिकरं पवित्रं नीलाम्बरं सुनयनं करुणानिधिं तम् ऐश्वर्यकार्यकरणं च विशालचित्तं वन्दे शनैश्चरमहं नवखेटशस्तम्
सर्वाधिदुःखहरणं ह्यपराजितं तं मुख्यामरेन्द्रमहितं वरं द्वितीयम् अक्षोभ्यमुत्तमशुरं वरदानमार्किं वन्दे शनैश्चरमहं नवखेटशस्तम् आकर्णपूर्णधनुषं ग्रहमुख्यपुत्रं सन्मर्त्यमोक्षफलदं शुकुलोद्भवं तम् आत्मप्रियङ्करं पारचिरप्रकाशं वन्दे शनैश्चरमहं नवखेटशस्तम् अक्षय्यपुण्यफलदं करुणाकटाक्षं चायुष्करं शूरवरं तिलभक्ष्यहृद्यं दुष्टाटवीहुतभुजं ग्रहमप्रमेयं वन्दे शनैश्चरमहं नवखेटशस्तम् ऋग्रूपिणं भवभयापहघोररूपं चोचस्थसत्फलकरं घटनक्रनाथम् आपन्निवारकं सत्यरिपुं वन्दे शनैश्चरमहं नवखेटशस्तम् एनोघनाशनं सदा मनार्तिकरं पवित्रं नीलाम्बरं सुनयनं करुणानिधिं तम् ऐश्वर्यकार्यकरणं च विशालचित्तं वन्दे शनैश्चरमहं नवखेटशस्तम् सर्वाधिदुःखहरणं ह्यपराजितं तं मुख्यामरेन्द्रमहितं वरं द्वितीयम् अक्षोभ्यमुत्तमशुरं वरदानमार्किं वन्दे शनैश्चरमहं नवखेटशस्तम् आकर्णपूर्णधनुषं ग्रहमुख्यपुत्रं सन्मर्त्यमोक्षफलदं शुकुलोद्भवं तम् आत्मप्रियङ्करं पारचिरप्रकाशं वन्दे शनैश्चरमहं नवखेटशस्तम् अक्षय्यपुण्यफलदं करुणाकटाक्षं चायुष्करं शूरवरं तिलभक्ष्यहृद्यं दुष्टाटवीहुतभुजं ग्रहमप्रमेयं वन्दे शनैश्चरमहं नवखेटशस्तम् ऋग्रूपिणं भवभयापहघोररूपं चोचस्थसत्फलकरं घटनक्रनाथम् आपन्निवारकं सत्यरिपुं वन्दे शनैश्चरमहं नवखेटशस्तम् एनोघनाशनं सदा मनार्तिकरं पवित्रं नीलाम्बरं सुनयनं करुणानिधिं तम् ऐश्वर्यकार्यकरणं च विशालचित्तं वन्दे शनैश्चरमहं नवखेटशस्तम् ऋग्रूपिणं भवभयापहघोररूपं चोचस्थसत्फलकरं घटनक्रनाथम् आपन्निवारकं सत्यरिपुं एनोघनाशनं सदा मनार्तिकरं पवित्रं नीलाम्बरं सुनयनं करुणानिधिं तम् ऐश्वर्यकार्यकरणं च विशालचित्तं वन्दे शनैश्चरमहं नवखेटशस्तम् सर्वाधिदुःखहरणं ह्यपराजितं तं मुख्यामरेन्द्रमहितं वरं द्वितीयम् अक्षोभ्यमुत्तमशुरं वरदानमार्किं वन्दे शनैश्चरमहं नवखेटशस्तम् आकर्णपूर्णधनुषं ग्रहमुख्यपुत्रं सन्मर्त्यमोक्षफलदं शुकुलोद्भवं तम् आत्मप्रियङ्करं पारचिरप्रकाशं वन्दे शनैश्चरमहं नवखेटशस्तम् अक्षय्यपुण्यफलदं करुणाकटाक्षं चायुष्करं शूरवरं तिलभक्ष्यहृद्यं दुष्टाटवीहुतभुजं ग्रहमप्रमेयं वन्दे शनैश्चरमहं नवखेटशस्तम् ऋग्रूपिणं भवभयापहघोररूपं चोचस्थसत्फलकरं घटनक्रनाथम् आपन्निवारकं सत्यरिपुं वन्दे शनैश्चरमहं नवखेटशस्तम्
येनोघनासन सदा मनार्तिकरं पवित्रं नीलाम्बरं शुनयनं करुणानिधिं तम् ऐश्वर्यकार्यकरणं च विशालचित्तं वन्दे शनैश्चरमहं नवखेटशस्तं सर्वाधिदुःखहरणं ह्यपराजितं तं मुख्यामरेन्द्रमहितं वरं द्वितीयम् अक्षोभ्यमुत्तमशूरं वरदानमार्किं वन्दे शनैश्चरमहं नवखेटशस्तम् आकर्णपूर्णधनुषं ग्रहमुख्यपुत्रं सन्मर्त्यमोक्षफलदं शुकुलोद्भवं तम् आत्मप्रियङ्करं पारचिरप्रकाशं वन्दे शनैश्चरमहं नवखेटशस्तम् अक्षय्यपुण्यफलदं करुणाकटाक्षं चायुष्करं शूरवरं तिलभक्ष्यहृद्यं दुष्टाटवीहुतभुजं ग्रहमप्रमेयं वन्दे शनैश्चरमहं नवखेटशस्तम् ऋग्रूपिणं भवभयापहघोररूपं चोचस्थसत्फलकरं घटनक्रनाथम् आपन्निवारकं सत्यरिपुं बलाढ्यं वन्दे शनैश्चरमहं नवखेटशस्तम् येनोघनासन सदा मनार्तिकरं पवित्रं नीलाम्बरं शुनयनं करुणानिधिं तम् ऐश्वर्यकार्यकरणं च विशालचित्तं वन्दे शनैश्चरमहं नवखेटशस्तं सर्वाधिदुःखहरणं ह्यपराजितं तं मुख्यामरेन्द्रमहितं वरं द्वितीयम् अक्षोभ्यमुत्तमशूरं वरदानमार्किं वन्दे शनैश्चरमहं नवखेटशस्तम् आकर्णपूर्णधनुषं ग्रहमुख्यपुत्रं सन्मर्त्यमोक्षफलदं शुकुलोद्भवं तम् आत्मप्रियङ्करं पारचिरप्रकाशं वन्दे शनैश्चरमहं नवखेटशस्तम् अक्षय्यपुण्यफलदं करुणाकटाक्षं चायुष्करं शूरवरं तिलभक्ष्यहृद्यं दुष्टाटवीहुतभुजं ग्रहमप्रमेयं वन्दे शनैश्चरमहं नवखेटशस्तम् ऋग्रूपिणं भवभयापहघोररूपं चोचस्थसत्फलकरं घटनक्रनाथम् आपन्निवारकं सत्यरिपुं बलाढ्यं वन्दे शनैश्चरमहं नवखेटशस्तम् येनोघनासन सदा मनार्तिकरं पवित्रं नीलाम्बरं शुनयनं करुणानिधिं तम् ऐश्वर्यकार्यकरणं च विशालचित्तं वन्दे शनैश्चरमहं नवखेटशस्तम् सर्वाधिदुःखहरणं ह्यपराजितं तं मुख्यामरेन्द्रमहितं वरं द्वितीयम् अक्षोभ्यमुत्तमशूरं वरदानमार्किं वन्दे शनैश्चरमहं नवखेटशस्तम् आकर्णपूर्णधनुषं ग्रहमुख्यपुत्रं सन्मर्त्यमोक्षफलदं शुकुलोद्भवं तम् आत्मप्रियङ्करं पारचिरप्रकाशं वन्दे शनैश्चरमहं नवखेटशस्तम् अक्षय्यपुण्यफलदं करुणाकटाक्षं चायुष्करं शूरवरं तिलभक्ष्यहृद्यं दुष्टाटवीहुतभुजं ग्रहमप्रमेयं
वन्दे शनैश्चरमहं नवखेटशस्तं ऋग्रूपिणं भवभयापहघोररूपं चोचस्थसत्फलकरं घटनक्रनाथम् आपन्निवारकं सत्यरिपुं बलाढ्यं वन्दे शनैश्चरमहं नवखेटशस्तम् येनौघनाशनं सदा मनार्तिकरं पवित्रं नीलाम्बरं सुनयनं करुणानिधिं तम् ऐश्वर्यकार्यकरणं च विशालचित्तं वन्दे शनैश्चरमहं नवखेटशस्तम् सर्वाधिदुःखहरणं ह्यपराजितं तं मुख्यामरेन्द्रमहितं वरं द्वितीयम् अक्षोभ्यमुत्तमशूरं वरदानमार्किं वन्दे शनैश्चरमहं नवखेटशस्तम् आकर्णपूर्णधनुषं ग्रहमुख्यपुत्रं सन्मर्त्यमोक्षफलदं शुकुलोद्भवं तम् आत्मप्रियङ्करं पारचिरप्रकाशं वन्दे शनैश्चरमहं नवखेटशस्तम् अक्षय्यपुण्यफलदं करुणाकटाक्षं चायुष्करं सुरवरं तिलभक्ष्यहृद्यं दुष्टाटवीहुतभुजं ग्रहमप्रमेयं वन्दे शनैश्चरमहं नवखेटशस्तम् ऋग्रूपिणं भवभयापहघोररूपं चोचस्थसत्फलकरं घटनक्रनाथम् आपन्निवारकं सत्यरिपुं बलाढ्यं वन्दे शनैश्चरमहं नवखेटशस्तम् येनौघनाशनं सदा मनार्तिकरं पवित्रं नीलाम्बरं सुनयनं करुणानिधिं तम् ऐश्वर्यकार्यकरणं च विशालचित्तं वन्दे शनैश्चरमहं नवखेटशस्तम् सर्वाधिदुःखहरणं ह्यपराजितं तं मुख्यामरेन्द्रमहितं वरं द्वितीयम् अक्षोभ्यमुत्तमशूरं वरदानमार्किं वन्दे शनैश्चरमहं नवखेटशस्तम् आकर्णपूर्णधनुषं ग्रहमुख्यपुत्रं सन्मर्त्यमोक्षफलदं शुकुलोद्भवं तम् आत्मप्रियङ्करं पारचिरप्रकाशं वन्दे शनैश्चरमहं नवखेटशस्तम् अक्षय्यपुण्यफलदं करुणाकटाक्षं चायुष्करं सुरवरं तिलभक्ष्यहृद्यं दुष्टाटवीहुतभुजं ग्रहमप्रमेयं वन्दे शनैश्चरमहं नवखेटशस्तम् ऋग्रूपिणं भवभयापहघोररूपं चोचस्थसत्फलकरं घटनक्रनाथम् आपन्निवारकं सत्यरिपुं बलाढ्यं वन्दे शनैश्चरमहं नवखेटशस्तम् येनौघनाशनं सदा मनार्तिकरं पवित्रं नीलाम्बरं सुनयनं करुणानिधिं तम् ऐश्वर्यकार्यकरणं च विशालचित्तं वन्दे शनैश्चरमहं नवखेटशस्तम् सर्वाधिदुःखहरणं ह्यपराजितं तं मुख्यामरेन्द्रमहितं वरं द्वितीयम् अक्षोभ्यमुत्तमशूरं वरदानमार्किं वन्दे शनैश्चरमहं नवखेटशस्तम् आकर्णपूर्णधनुषं ग्रहमुख्यपुत्रं सन्मर्त्यमोक्षफलदं शुकुलोद्भवं तम्
आत्मप्रियङ्करं पारचिरप्रकाशं वन्दे शनैश्चरमहं नवखेटशस्तम् अक्षय्यपुण्यफलदं करुणाकटाक्षं चायुष्करं सुरवरं तिलभक्ष्यहृद्यं दुष्टाटवीहुतभुजं ग्रहमप्रमेयं वन्दे शनैश्चरमहं नवखेटशस्तम् ऋग्रूपिणं भवभयापहघोररूपं चोचस्थसत्फलकरं घटनक्रनाथम् आपन्निवारकं सत्यरिपुं वन्दे शनैश्चरमहं नवखेटशस्तम् एनोघनाशनं सदा मनार्तिकरं पवित्रं नीलाम्बरं सुनयनं करुणानिधिं तम् ऐश्वर्यकार्यकरणं च विशालचित्तं वन्दे शनैश्चरमहं नवखेटशस्तम् सर्वाधिदुःखहरणं ह्यपराजितं तं मुख्यामरेन्द्रमहितं वरं द्वितीयम् अक्षोभ्यमुत्तमशुरं वरदानमार्किं वन्दे शनैश्चरमहं नवखेटशस्तम् आकर्णपूर्णधनुषं ग्रहमुख्यपुत्रं सन्मर्त्यमोक्षफलदं शुकुलोद्भवं तम् आत्मप्रियङ्करं पारचिरप्रकाशं वन्दे शनैश्चरमहं नवखेटशस्तम् अक्षय्यपुण्यफलदं करुणाकटाक्षं चायुष्करं सुरवरं तिलभक्ष्यहृद्यं दुष्टाटवीहुतभुजं ग्रहमप्रमेयं वन्दे शनैश्चरमहं नवखेटशस्तम् ऋग्रूपिणं भवभयापहघोररूपं चोचस्थसत्फलकरं घटनक्रनाथम् आपन्निवारकं सत्यरिपुं वन्दे शनैश्चरमहं नवखेटशस्तम् एनोघनाशनं सदा मनार्तिकरं पवित्रं नीलाम्बरं सुनयनं करुणानिधिं तम् ऐश्वर्यकार्यकरणं च विशालचित्तं वन्दे शनैश्चरमहं नवखेटशस्तम्